विश्वेशं माधवं धुण्डिं दण्डपाणिञ्च भैरवं वन्दे काशीं गुहां गंगां भवानीं मणिकर्णिकां। सभायां विराजमानान् पूज्यान् गुरुचरणान् प्रणम्य नान्वन्धकृतमनेकाल्त्वम् इति वचनमाश्रित्य यथामति विचारान् वक्तुमुपक्रमे। अनुबन्धानाम् अनेकान्तत्वम् एकान्तत्वम् इति विचार्य यदि सिद्धान्तरीत्या एकान्तत्वं स्वीक्रियते ननु एवमपि एकान्तत्वे अनेकालत्वादेव औषादीनां इमां परिभाषां तर्हि ननु एवमपि नाम अनुबन्धानाम् एकान्तत्व स्वीकृतेपि अनेकालत्वादेव औषादीनां सर्वादेशत्वसिद्ध्या एकान्त इदस्य विवरणं करणीयमिति एकान्तत्वं नाम किं चिन्तयन्ति एकान्तात्मकं ततोस्तः एवं चिन्तनं। तर्हि एकान्तत्वे अनेकालत्वादेव औषादीनां सर्वादेशत्वसिद्ध्या सिद्ग्रहणं व्यर्थम् अतः नानुबन्धकृतमनेकाल्त्वम्। इतः पूर्वं मङ्गलाचरणानन्तरं व्याख्यानतो विशेष प्रतिपत्तेन नहि संदेहात् लक्षणम् इति प्रथमोपन्यासमर्हन्तीं परिभाषाम् उपक्रम्य तस्य व्याख्यानं च प्रदाय तदनु यथोद्देशं संज्ञापरिभाषं कार्यकालं संज्ञापरिभाषम् इति अनयोः परिभाषावचनयोः उपादानं विहितं यतो हि सर्वशास्त्रोपकारकत्वात्। तदनु इत्संज्ञायाः प्राधान्येन निर्देशात् सिद्धान्तकौमुद्यामपि तथैव इत्संज्ञायाः प्राथम्येन तत्र सर्वशास्त्रोपकारकत्वात् प्रत्याहारसाधकत्वात् इत्संज्ञाविषयिणीं परिभाषामाह अनुबन्धाः अनेकान्ता इति। तदनु वस्तुतस्तु एकान्ता इत्येव न्याय्यं। तत्र एवमस्ति अनेकान्तत्वं नाम न एकान्तम् अनेकान्तम् अनवयवम् इत्यर्थः। एकः अन्तः अवयवः यस्य सत् नाम अत्र अन्तशब्दः प्रधानस्य बोधकः नाम यत्र शास्त्रकाराणां प्राधान्येन तात्पर्यविषयत्वं नास्ति तत्र अप्रधानत्वं भवति। यत्र तु शास्त्रकाराणां प्रधानत्वेन बोधविषयत्वं भवति तत्र प्रधानत्वम् अस्ति। यथा अय्युण इत्यत्र णकारस्य प्रत्याहारबोध्यत्वेन आचार्याणां प्राधान्येन बोधतात्पर्यविषयत्वम् अनुबन्धेषु नास्ति इति कृत्वा अनेकान्तत्वपक्षः समागतः। वस्तुतस्तु अनुबन्धानामपि अवयवत्वमेव अस्ति इति तत्र उक्तं। यतोहि आम् यतो इत्संज्ञकाः अनुबन्धाः तेषु अवयवानवेतु सन्देहे आह अनेकान्ता अनुबन्धा इति तत्र अवतरणं प्रदत्तम्। अनेकान्ता इत्यस्य अनवयवा इत्यर्थः यो हि अवयवः स कदाचित् तत्रोपलभ्यते एव अयं तु न तथा तदर्थभूते विधेये कदाप्यदर्शनात् इति अनेकान्तानुबन्धा इत्यस्य विवरणम्। एकान्तानुबन्धा इत्यस्य तु वस्तुतस्तु एकान्ता इत्येव न्याय्यं। शास्त्रे तत्रोपलम्भात् अन्यत्र अनुपलम्भाच्च अत्र नाम स्वघटितपदघटितपदघटितपदघटकबोधकावयवाः इति तात्पर्यम् एकान्ता इत्यस्य। यथा हेतुबोधकं पदम् अत्र हेतुबोधकं पदमस्ति शास्त्रे तत्रोपलम्भात् अन्यत्र अनुपलम्भाच्च। यथा सन घटकनकारः तर्हि अत्र शास्त्रे तत्र उपलम्भात् अन्यत्र उपलम्भात् इति हेतुद्वयं। यदि एवमुच्यते शास्त्रे तत्रोपलम्भात् उपलम्भात् यदि नाम शास्त्रे तत्रोपलम्भा इत्येव हेतु उच्यते तर्हि सकारस्यापि अन्यत्र उपलम्भत्वेन तत्र तस्यापि अवयत्वापत्तिः स्यात्। नाम अवयवत्वं नाम सन घटकनकारस्य अवयवत्वं चिकीर्षितमस्ति। तर्हि शास्त्रे तत्रोपलम्भा इत्यस्य किं तात्पर्यमस्ति? शास्त्रे तस्य नाम गुप्तेच् किद्भ्यः सन इत्यत्र यः नकारः अनुबन्धः तस्य तत्र उपलम्भः वर्तते। किन्तु यदि एतावदेव उच्यते तत्रोपलम्भात् तद् नकारस्य शास्त्रे उपलम्भः अस्ति एव, अतः उच्यते अन्यत्र अनुपलम्भात्।
एकजातीय संबंधेन येन संबंधेन तत्र अवयवत्वं चिकीर्षितं तेन संबंधेन अन्यत्र अनुपलभ्यमानत्वं भवेत्। समवाय संबंधेन सनवयवनकारस्य सनि विद्यमानत्वेपि तेनैव संबंधेन एकजातीय संबंधेन अन्यत्र अनुपलम्बत्वात् न अन्य प्रत्ययस्य अवयवत्वापत्ति नकारस्य। किमर्थम् एकजातीय संबंधेन निवेश्यते? अतएव तो एक जाति संबंधेन नोच्यते तर्हि अन्येन केनचित् संबंधेन कालिकादि संबंधेन नकारस्य क्वचित् अन्यत्रापि प्रसक्तत्वात्। शाखा वृक्षोपलभ्यते अन्यत्रापि संयोगेन भूमौ उपलभ्यते। यदि संबंध विशेषस्य निवेशः न क्रियते आम् तर्हि काकः वृक्षोपलभ्यते अन्यत्रापि उपलभ्यते एव। तदानीं न उपलभ्यते। शाखा वृक्षोपलभ्यते अन्यत्र न उपलभ्यते। अवयवः अस्ति काकः कुत्र उपलभ्यते? वृक्षादिषु एवं तत्र अन्यत्र न उपलभ्यते। तर्हि अयमपि अवयवः स्यात् एक जातीय संबंधेन। एवञ्च यदि उच्यते शास्त्रे तत्रोपलम्भात् अन्यत्रानुपलम्भाच्च इत्येव यदि अन्यत्र अनुपलभ्यमानत्वमेव यदि हेतुत्वेन स्वीक्रियते तर्हि काकदन्तादीनां कुत्रापि अनुपलभ्यमानत्वात् तद्वत् तेषामपि अवयत्वापत्तिः स्यात्। अतएव उभयं नागेशेन तत्र उपात्तं शास्त्रे तत्रोपलम्भात् अन्यत्र अनुपलम्भाच्च। किमस्ति? द्वयोः उपन्यासः शास्त्रे तत्रोपलम्भात् अन्यत्र अनुपलम्भाच्च। इदानीं वस्तुस्तु एकान्ता इत्येव न्यायमिति कृत्वा एकान्तत्वपक्षस्यैव तत्र समर्थनं विहितम्। अत्र ननु एवमपि एकान्तत्वस्वीकारेपि औषादीनां यतोहि इदानीं किमस्ति भवद्भिः अनुबन्धानाम् एकान्तत्वम् अङ्गीकृतम्। अनुबन्धानाम् इत्संज्ञक वर्णानाम् एकान्तत्वं न अवयवत्वम् स्वीकृतम्। तर्हि अष्टाभ्य औस् इत्यत्र अष्टन जस् इति अवस्थायाम् अष्टाभ्य औस् इति सूत्रेण औसादेशे यतोहि तत्र अष्टाभ्य औस् एव अष्टनाय भक्तव् इति निर्देशसामर्थ्यात् तत्र आह्लादोऽपि आत्मं भवति। तर्हि अष्टा एवञ्च जसा स्थाने सित्वा सर्वादेशो भवति। इदानीं तु अतएव महर्षिणा पाणिनिना सिद्धग्रहणं कृतम्। अनेकाल सर्वसिद्ध सूत्रे सिद्धग्रहणं विहितं सित्वा सर्वादेशार्थम्। इदानीं तु तत्रापि अनुबन्धानाम् एकान्तत्व स्वीकारे षकारस्य औ इत्यस्य अविवत्वात् तत्र उपलभ्यमानत्वात् अनेकालत्वात् अनेकालत्वादेव सर्वादेशत्वसिद्ध्या सिद्धग्रहणं व्यर्थम्। सर्वादेशसिद्धे अनेकालत्वात् सर्वादेशः सिद्धः। तर्हि अनेकाल सूत्रे सिद्धग्रहणं व्यर्थम् इति तात्पर्यं। सिद्धग्रहणं व्यर्थम् इत्यस्य अनेकाल सर्वसिद्ध सूत्रे सिद्धग्रहणं व्यर्थं यतोहि सर्वादेशत्वस्य अनेकालत्वेनैव सिद्धत्वात्। अनेकाल स्वीकर्तव्यमेव अस्ति। अनेकालत्वम् अनेकालात् स्वीकर्तव्यं सूत्रे। किमर्थं? किम् अनेकालः किमर्थं स्वीकर्तव्यं? यत्र एक एव अस्ति तत्र तस्य सर्वादेशत्व निराशाय। अस्माकं यत्र जरसादेशादौ यत्र अनेकालत्वम् अस्ति तत्र सर्वादेशार्थत्वं अस्ति एव। एवं यदि अनुबन्धः अवयवः तर्हि अनेकालः भवत्येव। एवं तर्हि अनेकालत्वादेव सिद्धे सिद्धग्रहणं किमर्थं? कस्मिन् सूत्रे? अनेकाल सर्वसूत्रे सिद्धग्रहणं किमर्थं? किं सूत्रं करणीयं तर्हि? अनेकाल सर्वस्य इत्येव सिद्धग्रहणं मास्तु। तर्हि अत्र उच्यते इति अवतरणम्। अतएव नानुबन्धकृतम् अनेकालत्वम् अनुबन्धकृतम् अनेकालत्वं अनुबन्धकृतम् अनेकालत्वव्यवहारो न भवति इति। अनुबन्धेन कृतं अनेकालत्वव्यवहारं तद् न तेन सित्वा तत् अनेकालत्वं वक्तुं न शक्यते। अतः सिद्धग्रहणम् आवश्यकम् इति मूलकाराणाम् आशयः। अत्र एवं प्रश्नः भवति सिद्धग्रहणं यदि व्यर्थं भवेत् तदा भवद्भिः एवं वक्तुं शक्यते। अत्र तु सिद्धग्रहणं चरितार्थमस्ति। कुतः इत्युक्ते घ्वसोरेद्धावभ्यासलोपश्च इति सूत्रे भगवता भाष्यकृता किं कृतं? घूसंज्ञकानाम् आस्थादीनां च एत्वं स्यात् आर्धातुके किति लिङ्गि इति सूत्रस्य अर्थः। उदाहरणमस्ति देहि। तर्हि अत्र दा नाम किं दुडाय दाने इति धातुः
तस्य लोट् लकारे मध्यम पुरुष एक वचने सिप् प्रत्यये कृते सपि प्राप्ते तत्र जुहोत्यादिगणत्वात् जुहोत्यादिभ्यः स्लुः स्लव इत्यनेन द्वित्वे दा दा हि इति स्थितिः। अत्र घ्वसोरे धावभ्यासलोपश्च इति सूत्रेण घुसंज्ञा अस्ति, यतोहि दादा घोदावि सूत्रेण अत्र घुसंज्ञा वर्तते दारूपत्वस्य अत्र विद्यमानत्वात्। तर्हि घुसंज्ञकानां मास्थादीनां च एत्वं स्यात्, अभ्यासस्य एत्वं भवति। आर्धातु अभ्यासस्य लोपः एवं तस्यैव कितिलिङ्गि परे एत्वं भवति। तर्हि कितिलिङ्गि नाम कित्वमस्ति एव, अपि नाम किं गित्वत् अस्ति, अपि सार्धातुकं गित्वत्। तर्हि गित्वत् अतः गित् प्रत्ययः हि इति अत्र अस्ति एव। एवञ्च अभ्यासलोपः तर्हि एवञ्च एत्वं। तर्हि भगवता अत्र उक्तं यः लोपः अस्ति सः अन्तिमः आदेशः अस्ति इति कृत्वा दा घट अकारस्य भवेत्, दा सम्पूर्णस्य लोपः न भवेत्। अतएव भगवता भाष्यकृता किं कृतं, लोपश्च इति सित्वा सर्वादेशः। अतः यः लोपः अस्ति सः सिद् अस्ति। सित्वात् नाम लोपः इति पृथक् पदं, श इति पृथक् पदं, भिन्नं पदं स इति पृथक्, पुनः संयुगान्तलोपः इति कृत्वा लोपश्च नाम लोपश्च इति अस्ति, सकारस्य लोपः संयुगान्तलोपः। तर्हि सित्वा सर्वादेशार्थम् अत्र सिद्धकरणम् आवश्यकमस्ति, यतोहि अतः आवश्यकम्। अतः अत्र लोपः अनेकाला नास्ति वा? न, लोपः अनेकाला नास्ति, तस्य अवयवत्वे तदा अभावरूपत्वात्। अभावरूपत्वात् लोपस्य अभावरूपत्वात्, अभावे कश्चन अवयवः न भवति, अतः अनेकालत्वादेशः न विशति, तदर्थं सिद्धकरणम् आवश्यकम्। न वक्तुं शक्यते। अतः उच्यते भाष्यम् अनेकालत्व पक्षस्वीकारेण अस्ति। नाम घसोरेद्धावभ्यासलोपश्च इत्यत्र भवद्भिः द्वन्द्वपक्षे इदं भाष्यम् अस्ति, एकान्तपक्षे इदं भाष्यमेव नास्ति। अतः अत्र सिद्धग्रहणं चरितार्थम् इति वक्तुं न शक्यते, यतोहि अयं विचारः एकान्तपक्षे नास्ति। यतोहि एकान्तपक्षे तु तस्य अवयवेव नास्ति, एकान्त अवयव नास्ति। लोपः अभावरूपः, सकाराभावरूपः अवयव न भविष्यति। एकान्तपक्षे तो नायं विचारः, अनेकान्तपक्षे समीपे अवयत्वारोपः। एवं समीपे सिद्किद् इत्यादौ यथा समीपे अवयत्वारोपः तद्वत् अत्रापि अवयत्वारोपः, आरोपित अवयवः। अतः अनेन सिद्धग्रहणस्य व्यर्थतामेव। इदानीम् अयं प्रश्नः आगतः, यद् भवद्भिः किं बोधकवृत्ति अनेकालत्वं स्वीक्रियते वा बोध्यवृत्ति अनेकालत्वम् अङ्गीक्रियते? यदि उच्यते बोधकवृत्ति अनेकालत्वे भवद्भिः सर्वादेशः अङ्गीक्रियते वा बोध्यवृत्ति अनेकालत्वे? यदि बोधकवृत्ति अनेकालत्वं सर्वस्य आदेशो भवति इति उच्यते, तर्हि किं स्यात्? पादस्य लोपो हस्त्यादिभ्यः। अत्र यः बोध्यः अस्ति स बोध्यः स बोध्यः तो अभावरूपः, तस्य किम् अभावरूपत्वात्। अतः तत्र किं भवद्भिः यदि उच्यते बोधकवृत्ति अनेकालत्वं, तर्हि पादस्य लोपो हस्त्यादिभ्यः लोप शब्दः बोधकः स तु अनेकाल अस्ति, तर्हि तस्य किं सर्वादेशत्वापत्तिः स्यात्। अतएव बोधकवृत्ति अनेकालत्वं नाङ्गीकर्तुं शक्यते। अतः अगत्या बोध्यवृत्ति अनेकालत्वमेव स्वीकरणीयं। तर्हि इदानीं यदि बोध्यवृत्ति अनेकालत्वं स्वीक्रियते तर्हि जस् औस् इत्यत्र नाम यद् औसादेशः यः सिद् अस्ति तत्र बोध्यस्तु एकालेव, तद् अनेकालत्व प्राप्तिर्नास्ति, सिद्धग्रहणम् आवश्यकम्। अतः व्यर्थं नास्ति। तर्हि कथं भट्टनागेशेन नानुबन्धकृतम् अनेकालत्व इति परिभाषा ज्ञापनाय अनेकालत्व इति ज्ञापनाय सिद्धग्रहणं व्यर्थं विधाय सिद्धग्रहणं परिभाषावचन ज्ञापकम् इति कथम् उक्तम् इति प्रश्नः। अत्र उच्यते, अत्र औस् इत्यत्र यः सकारस्य इत्संज्ञा वर्तते तस्याः इत्संज्ञायाः नाम यद् वर्णवृत्तिधर्मत्वम् आदाय नाम सित्वा तत्र सर्वादेशः तेन लोपः, तर्हि लोपः अत्र आदेशरूपः। आदेशरूपत्वात् स्थानिवदादेशो नलविधः इति शास्त्रमाध्यमेन
आनुमानिक स्थान्यादेश भावेन अत्र वर्ण नाम अल्प नाम अलवृत्ति धर्मावच्छिन्न विधेयतायाः अत्र आरोपः क्रियते। तस्य लोपः अत्र सित्वात् सर्वादेश नाम सित्वात् नाम सकारस्य संज्ञात्वात् लोपः औस् इत्यत्र तर्हि लोपः अत्र आदेशरूपः तर्हि आदेश तकारस्य स्थाने यद्यपि लोपः यद्यपि वर्णस्यैव लोपः अस्ति किन्तु आनुमानिक स्थान्यादेश भावे जस इत्यस्य स्थाने औस् इति आदेशः तर्हि तस्मिन् काले तु तस्यापि नाम स्थान्यादेश भावेन तत्र किं त्वं स्थानिवृत्ति अनेकालत्वम् इदानीम् औ इत्यत्रापि अस्ति एव अनेकालत्वादेव सिद्धिरस्ति सिद्धग्रहणं व्यर्थमेव यतोहि अत्र सित्वात् सर्वादेशः वक्तुं न शक्यते यदि उच्यते किन्तु अत्र एवम् उच्यते स्थानिवदादेशो अनलविधौ इत्यस्य अनलविधौ इति निषेधांशः अर्थात अलवृत्ति धर्मावच्छिन्न भिन्न विधौ अल्पव्यापी धर्मावच्छिन्न भिन्न विधौ आदेश स्थानिवत् अल्पव्यापी धर्मावच्छिन्न विधौ तो न स्थानिवत् अत्र सकारस्थो यः एक अल तद्वृत्ति सित्व धर्मावच्छिन्न नाम सित्वात् अत्र लोपः अस्ति इति कृत्वा अलवृत्ति अयं विधिः अल्पव्यापो धर्म सत्वं तद्घटितो धर्मः नो विधिः लोप विधिः स्थाने न स्यात् तदा उच्यते अत्र अनल विधौ इति निषेधांशः न प्रवर्तते यतोहि यदि अनल विधौ इति निषेधांशः यदि प्रवर्तेत तदा अस्माभिः एवं वक्तुं शक्यते यत् निषेधः भवेत् एवं तर्हि सिद्धग्रहणं भवद्भिः यतोहि अत्र अस्माभिः किं कृतम् आदेशे स्थानिवद् भावेन आदेशेपि अनेकालत्व व्यवहारः स्वीकृतः अनलविधौ इति निषेधांशः इदानीम् उच्यते प्रवर्तते अस्माभिः उच्यते न प्रवर्तते कुतः इत्युक्ते न ल्यपि इति ज्ञापकात् न ल्यपि इत्त्वविधायकं तद् ल्यपि परतः न भवति इति वदति प्रधाय इति उदाहरणं तर्हि प्र उपसर्गपूर्वकात् दुढाय धारणपोषणयोः इति इत्यस्मात् धातोः समानकर्तृकयोः पूर्वकालिक्त्वा इति सूत्रेण त्वा प्रत्यये क्वचित् प्राध इति सूत्रेण समासे प्रल्यपि प्रधाय इति स्थितिः एवं प्रदाय इति स्थितिः समासे नए पूर्वक्तो ल्यप् ल्यवादेश अक्त्वा इत्यस्य स्थाने प्रदाय प्रधाय इति स्थितिः अत्र आम् अत्र घूमास्था गापा जहाति सांघलि इति सूत्रेण घुमास्थादीनाम् आकारस्य इत्वं भवति कितिलिङ्गि नाम किति प्रत्यये परतः कितिलिङ्गि च प्रत्यये परतः अत्र कित्वम् अक्त्वा वृत्ति यद् कित्वं तद् यदि आदेशेपि स्यात् नाम ल्यपि परतः यदि भवेत् तदा ल्यपि यदि आगच्छेत् तदा इत्वं प्राप्नोति तद् निषेधाय न्यलपिति सूत्रम् आवश्यकं भवेत् किन्तु कित्वं तु अलवृत्तिम अलमात्रवृत्ति धर्मः यतोहि कवृत्ति धर्म कत्वं तद्वृत्ति धर्मः कित्वं कित्वं विधौ आदेशो इदानीं न स्यात् तर्हि कित्वस्य अत्र अतिदेशाभावात् इत्वस्य अप्रसक्तेः तन्निषेधकरणाय सूत्रमेव व्यर्थं स्यात् अतएव नल्यपि इति ज्ञापकात् अल्पव्याप घटित धर्मावच्छिन्नोद्देशताग विधौ अस्माभिः स्थानिवद् न प्रवर्तते अनुबन्धकार्ये अनलविधौ इति निषेधः न प्रवर्तते अतः इदानीम् आनुमानिक स्थान्यादेश भावेन अनेकालत्वं नाम स्थानिवृत्ति अनेकालत्वं नाम औस् इत्यत्र किं जस् सस् इति अवस्थायां यत् औस् आदेशः तस्यापि अनेकालत्वम् अस्त्येव अतः सिद्धग्रहणम् इदानीं तत्र अनेकालत्वात् तत्र किं नाम अनेकालत्वादेव अत्र सर्वादेशत्व सिद्ध्या सिद्धग्रहणं व्यर्थं सत् परिभाषां ज्ञापयति नानुबन्धकृतम् अनेकालत्वम् अनुबन्धकृतम् अनेकालत्व व्यवहारो न भवति परिभाषार्थस्तु नाम अनुबन्धत्व नाम अल्पव्यवहार बोधनद्वारा नाम अल्पव्यवहारेण अनेकालत्व व्यवहाराभाव बोधनद्वारा अनेकालत्वं न भवति इति तात्पर्यम्
नाम सर्वादेशत्वं यथा न भवेत् तथा प्रयतनीयम् इति तात्पर्यम्। अतः पूर्वं किम् आगच्छति अनुबन्धत्व व्यवहारं अनुबन्धत्वस्य व्यवहारं पूर्वं सम्पादयति, तद्वारा अनेकालत्वं निवारयति। तदा अनेकालत्वं निवारयति। अतः सिद्धग्रहणं ज्ञापकम् इत्यस्य तात्पर्यमस्ति नलपि एतदपि ज्ञापकमस्ति। एतद्द्वारा इदं ज्ञापकम्, एतद्माध्यमेनैव ज्ञापकम्। एतद्माध्यम अतएव सर्वादेशत्वं यथा न भवेत् तदर्थं प्रयतनीयम् इति वक्तव्यमस्ति। अतएव अशब्दात् आचारात् क्विपि एवं एकः पक्षः अशब्दात् आचारे क्विपि कृते अथवा घञ् प्रत्यये कृते घञ् इत्यस्य एव आचरति इति एवं घञ् प्रत्यये इदानीं घञ् प्रत्ययः इति स्थितिः। अतो लोपे इति सूत्रेण किम् अकारस्य लोपः इदानीम् अवशिष्टः। यदि नानुबन्धकृतम् अनेकालत्वं नाङ्गीक्रियते तर्हि अत्रापि किं स्यात् नाम किं दीर्घः स्यात्। यतोहि अत्र अदन्तत्वं स्यात् इदानीं तस्य, तर्हि तस्य अनेकालत्वात् अत्र सर्वादेशत्वापत्तिः स्यात्। एवं नाम अप्रत्ययात् अशब्दात् घञ् प्रत्ययः अवगतः, तर्हि अतो लोपे सति सनातन धातु संज्ञा आकार लोपे इति जातम्। इदानीं किं कर्तव्यमस्ति? अत्र यदि नानुबन्धकृतम् अनेकालत्वं नाङ्गीक्रियते तर्हि अत्रापि अनुबन्धकृत अनेकालत्वम् आश्रित्य सर्वादेशः स्यात्। अनुबन्धकृत अनेकालत्वं यदि अनुबन्धकृत अनेकालत्वं नास्ति तर्हि अत्र घञ् प्रत्यय संज्ञा भवति, अकारस्य अनेकालत्वे अस्ति, तर्हि अत्र सर्वादेशः स्यात् इति अकारस्थाने एवं इति उक्त्वा विरमामः।